भजयति राजं भजयति राजं भजयति राजं भवभीरो श्रीरङ्गे सज्जयाश्रयकेतुः श्रितजनसंरक्षणजीवातुः भवभयजलधेरे सहि सेतुः पद्मानेतुः प्रणतो हेतुः आदो जगदाधारः शेष स्तदनु सुमित्रानन्दनवेश तदुपरि घृतहलमूसल्विशेष स्तदनन्तरमभवदुरशेष भुङ्गते वैशिङ्कमसुखमन्यः प्रचकास्ते वानसनन्यः इति यस्तत्त्वः प्राह वदान्यस्तस्मादिक्कं को नो वदनयः नष्टे नयने कस्यालोक स्थिते मते कस्य विवेकः क्षीणे पुण्ये कसुरलोक कामे धूते कस्तव शोकः निशिवनिता सुखनिद्रालोल प्रातः परदूषणपटुशील अन्तयार्ति निजयायुष्काल किं जानाति नरपशुलील केचिलीलालालसगतय केचिद्वलालितरतय केचिदोला इतहतमतयः के अपि न सन्तय चिर्तयति पतयः यावान् बलो जरया देहस्ता वान् प्रबलो विषये मोहः वसचि विरक्तिः श्रुतिपरिवाहो मनसि हितसत्त्वपरोऽपि विवाह कलुषनिकायं ललनाकायं पशयन्मुहसि सायं सायं जहि जहि हेयं तदवसायं स्मरनिरपायं चरमोपायं रात्रिनिन्दवमपि भिक्षाचर्या कलहायेवागच्छति भार्या मध्ये बान्धवसेवाकार्या कथय कदा तव देवस्पर्या अन्धनं नयनं भूमौ शयनं मन्दनं वचनं मलिनं वदनं तस्मिल्लाङ्कले कोप्तुं सदनं वाक्चसि दत्ततनुजानयनम भजयति राजं भजयति राजं भजयति राजं भवभीरो तालकछद्कृतकृतजकुटीर प्रतिग्रहसन्ध्याकवलाहार विविधपटचरभारक्रूरसो अपविद्यातृसमहङ्कारः मन्त्रद्वयविशुद्धो यागस् सर्वारम्भविरागस्त्यागः कर्तुं शक्यो न खलो योगः किन्तु यतिसगुणामृतभोगः उपरि महोपलवरसासारो मार्गे कण्टककर्दं पुरा कक्षे भारसि सरसि किशोरस् सुखयति घोरकं संसार भजसि वृथा विषयेषु दुरासां विविधविचित्रमनोरथपासां कियदपि लभसे न हि तत्रेकं किन्तु व्रजसि महान्तं शोकं कश्चन लोके करपुटपात्र पातुं सुतमाश्रितमठसत्र
तस्मिन् वृन्धति तं सकलत्रः सपतिहिरण्डासुत इति पुत्र मनुजपतिं वादिगधपतिं वा जलजभवं वा जगधिकं वा ममतामह कृतिमलिनो लोको निन्दति निन्दति निन्दत्येव पापहतो वा पुण्ययुतो वा सुरनरतिरजतीव भवो वा रामानुजपदतीर्थान्नमुक्तिं वन्दति वन्दति वन्दितदेव गुणगुणिनो भेदः किल नित्यस्य चिदचिद्द्वैपरभेदः सत्यः तद्द्वैदेहो हरिरिति तत्त्वं पश्य विशिष्टाद्वैतं तत्त्वं यतिपतिपदजलकणिकासेक कश्चतुरक्षरपदयुग्मविवेक यस्य तु सालन्नर्गवलोकस्तस्य पदेन हतोऽयं लोकः चिन्तय सर्वं चिदचिदुपं तनुरिति यस्य हरेरनुरूपं कस्मात् स्मितलङ्घयसि कोपं पश्याद् भजसि दुरापं तापं भजयति राजं भजयति राजं भजयति राजं भववीरो यश्चतुरक्षरमन्त्ररहस्यं वेदतमेव व्रीहिणि सदस्यं तचरणद्वैदास्यमुपास्यं त्वद्विपरीतं मतमपाहास्यं श्रीवैष्णवकुलगुणदूषणचिन्तां मा कुरु निजकुलशीलाहन्तां यतिपतिरेव हि गुरुरेतेषामिति जानीहि महत्त्वं तेषां विद्वान् निपुणा वयमित्यन्ये हद्वाधननी वयमित्यन्ये सत्कुलजाता वयमित्यन्ये तेषु कलिं परिपूर्णं मन्ये यं किङ्करकरमूले शूले पतदभियाति हि फाले फाले दहति तनुं प्रतिकूले काले केरमयसि तत्काले बाले सुमसुकुमारं शोभितमारं रतिसुखसारं युवतिशरीरं गतजीवितमतिघोरविकारं दृष्ट्वा गच्छसि दूरं दूरं नरिवाहनगजतुरङ्गारूढा नारीसुतपाषाणगुणगूढा नानारञ्जकविद्यापोढा नागरिका किं यतयो मूढा यस्य मुखस्था यतिपतिसूक्ति स्तस्य करसस्त्या विलसक्तिमुक्ति नरके पतितं नवनवयुक्तिनर्हि रक्षति सामान्यरुक्तिः श्रुतिशिरसामन्त्यन्त्यविदुष्यं सूत्रानविमतमतिद्वैदुष्यं प्रथममङ्गलमनुत्रविशेष्यं प्रलपसि प्रियं त्वा कृतकृतभाष्यं तस्य करजारविदूषकधूर्ता मस्करिमोनिदिगम्बरवृत्ता गुप्तघनीकृतधनमदमत्ता गुरवः किं परवचकचिताः कान्तिमती सुकुमारकुमारं केशवसिंहकिशोरमुदारं रामानुजमहिराडवतारं मोकान्धानपि मोक्षयितारं भजयति राजं भजयति राजं भजयति राजं भववीरो कासायम्बरकवचितगात्रं कलितकमण्डलुदण्डपवित्रं विधृतशिखा हरिणाजिनसूत्रं श्रीमाधवसेनापतिमित्रं यामुन्नपूर्णकृपोज्ज्वलगात्रं रामाज्ञाक्षमुनिचरणपात्रं कोमलसठरिपुपदयुगमात्रं
श्रीमाधवसेनापतिमित्रं सालग्रामे सर्वहितार्थं येनास्थापि गुरुः पदितर्थं तत्कुलदेवतहितपुरुषार्थं सकलोपायाधिकचरमार्थं प्रवचनसक्तप्रज्ञायुक्त परहितसक्त परमविरक्त नानादैवतभक्त्या युक्त न भवति मुक्तो भवति न मुक्तः। सन्तयज सकलमुपायाचरणं व्रजरामानुजचरणो शरणं पश्यसि तमसः पारं नित्यं सत्यं सत्यं पुनरपि सत्यं भगवद्रामानुजशतत्रिंश सालग्रामगुरुतं वस्यः क्रोण्डिन्यः कविरापवित्रं रङ्गार्यो यतिराजस्तोत्रं भजयति राजं भजयति राजं भजयति राजं भववीरो भजयति राजं भजयति राजं भजयति राजं भववीरो।